गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। मातापितृभ्यो नमः। श्रीमन्नारायण रामानुजतिभ्यो नमः। ओम श्रीमते रामानुजाय नमः। ओम नमो वेंकटेशाय। తూముకుంట స్వయంభూ సింహముఖ శ్రీ కళ్యాణ వెంకటేశ్వర స్వామి దేవాలయంలో ప్రతిరోజు కూడా వేద పఠనంలో భాగంగా ఈరోజు హరే ఓం మహిఘ్రన్నం యజ్ఞే అగ్నిరాయ స్పోషాయ సుప్రజాస్తమాయ సువీర్యాయ మాముదేవతాః సచింతాం అపాం పృష్టమసీయోనిరగ్నేః సముద్రమపితః పిన్వమానం వర్ధమానో మహా ఆజపుష్కరే దివో మాత్రయావనిమ్నా ప్రదుస్వః బ్రహ్మజజ్ఞానం ప్రథమం పురస్తాద్విషీమతః సురుచోవేన ఆవహ స బుజ్ఞా ఉపమా అస్య విష్టాః సతస్య యోనిమసతస్య వివహ हिरण्यगर्भः समवर्तत अग्रे भूतस्य जातः पतिरेकासीत् सदाधार पृथिवीं ज्यामुते मां कस्मै देवाय हविषा विधेम द्रप्सस्य स्कन्द पृथिवीमनुज्यामिमं च योनिमनुयस्य पूर्वः समानं योनिमनुसञ्चरन्तं द्रुप्सं जुहोम्यनुसप्तहोत्राः नमोस्तु सर्पेभ्यो ये के च पृथिवीमनुये अन्तरिक्षे ये दिवितेभ्यः सर्पेभ्यो नमः यो इषवो यातु दानानां ये वा वनस्पतिरनो ये वा वटेषु शेरते तेभ्यः सर्पेभ्यो नमः ये वामीरोचने दिवो ये वा सूर्यस्य रश्मिषो येषामप्सु सदस्कृतं तेभ्यः सर्पेभ्यो नमः कृणुष्व वाजः पसितं न पृथ्वीं यायिराजेवा महाः इबेन त्वश्वीमनुप्रसीतिं प्रसितिं दृणानोस्तासि विद्यरक्षसस्तपिष्टैः तव भ्रमास आशोया पतञ्जनुस्पृशदृशताशोषो आशोषो चानः तपोष्यग्ने जुह्वा पतङ्गानसन्धितो विसृज विश्वगुल्काः प्रतिस्पृशो विसृजतोर्नितमो भवा वायुर्विश्वो अस्या अदब्धः यो नो दोरे अगशसो यो अन्त्यग्ने मागिश्चेव्यतिराददर्शेद उदग्ने दिष्टप्रत्यातनुष्यन्यत् मित्राः ओशतात्तिग्महेते यो नो अराति समिधानचक्रे नीचातं दक्ष्यतसं न शुष्कम् ऊर्ध्वो भवप्रति विद्याद्यस्मदाविष्कृणुष्वद्येव्यान्यग्नेः अवस्थिरातनु हि यातु जोनां जामिमजामिं प्रमृणीः शत्रोन् अग्ने इष्ट्वा तेजसा साधयामि अग्निर्मूर्धादिवककुत्पति पृथिव्यायम् अपारेतासि चिन्मति इन्द्रस्य तोजसा साधयामि भुवो यज्ञस्य रजसस्य सीतायत्रा नियुद्भिः सचसे शिवाभिः दिवि मूर्धानं ददिशे स्पर्शां जिह्वमग्ने चक्रुषे हव्यवाहम् ध्रुवासे तरुणास्तृता विश्वकर्मनामात्वा समुद्रा उन्मदिन्मा सुवर्णो अव्यदमाना पृथिवीं द्रुहा प्रजापतिष्ट्वा साधयत्वं पापृष्टे समुद्रस्येमन् व्यचस्वतीं प्रदस्व पृथिव्यसे भोरसे भूमिरस्य दिरसे विश्वधाया विश्वस्य भुवनस्य दत्री पृथिवीं यच्छ पृथिवीं दृह पृथिवीं माहेशीः विश्वस्मे प्राणाय पानाय व्यानायोदानाय प्रतिष्ठायै चरित्राय अग्निष्ट्वा पिपातु मय्या स्वस्याचरिश्चर्दिशा शन्तमेन तया देवतयाङ्गिरस्वध्रुवासीदा खण्डात् काण्डात् प्ररोहन्ति परुषस्परिः एवानो दूर्वे प्रतनुसहस्रेण शतेन च
याशतेन प्रतनोषि सहस्रेण विरोहसि तस्यास्त्ये देवीष्ठके विदेम हविषा वयं यास्ते अग्ने सूर्ये रुचो दिवमातन्वन्ति रश्मिभिः ताभिर्नोः अद्य सर्वाभिरुचे जनाय नस्कृतिः यावो देवा सूर्ये रुचो गोष्पस्वेषु या रुचः इंद्रा आग्निताभिः सर्वाभिरुचं नो दत्त बृहस्पतेः विराट् ज्योतिरधारयत् स्वराट् ज्योतिरधारयत् प्रजापतिष्ट्वा साधयतु पृष्ठे पृथिव्या ज्योतिष्मतीं विश्वस्मै प्राणायापानाय व्यानाय विश्वं ज्योतिर्षसा ज्योतिर्यश्च अग्निष्टेधिपतिस्तया देवतयाङ्गिरस्वध्रुवासीदः मधुष्यमाधवश्च वासन्तिका आवृतो अग्नेरन्तश्लेषोऽसि कल्पेतां द्यावा पृथिवी कल्पन्तामाप ओषधयः कल्पन्तामग्नयः पृजग्मम ज्येष्ठाय संव्रताः ये अग्नयः समनसोऽन्तराद्या वा पृथिवी इमे वासन्तिका वृतो अभिकल्पमानाः इंद्रमिव देवा अभिसंविशन्तु तया देवतयाङ्गिरस्वध्रुवे सीदतम् आषाढासि सहमाना सहस्वाराति सहस्रपुतनायतः सहस्रवीर्यासि सामाजिन्वः मधुवातारुतायते मधुक्षरन्ति सिन्धबहमाद्विर्नः सन्तोषदे मधुनक्तमुतोषसि मधुनुत्पात्तिबहरज मधुज्योरस्तु न पिता मधुमान्नो वनस्पतिर्मधुमास्तु सूर्यमाद्गीर्घावो भवन्तु नः अपां गम्बन्तीद मात्मा सूर्यो पिता अप्सीन्माग्निर्वैश्वानरः अच्छिन्नभद्रा प्रजा अनुवीक्ष्य स्वानुत्वा दिव्या वृष्टिसजताम् त्रीन्द्र मुद्रान्द्रमस्रभद् स्वर्गानपाम्बतिर्वृषभः इष्टकानाम् पुरीचिं वसानसुकृतस्य लोके तत्र गच्छ यत्र पूर्वे परेताः महीज्यो पृथिवी जन इमं यज्ञे मिमिक्षतां विप्लुतां नो भरीमपि विष्णोः कर्माणि पश्यत अय्यतो व्रतानि भस्वसे इन्द्रस्य युज्यः सखाः ध्रुवासी तरुणेतो यज्ञे प्रथममेभ्यो योनिभ्यो अधिजातवेदाः स गायत्रा तिष्ठभानुष्ठुभा च देवेभ्यो हव्यं वहतु प्रजानन् इषेराये रमस्व सहसि द्युम्न ऊर्जे अपत्याय सम्राडसि स्वराडासि सारस्वत्याच्योत्सोप्रावताम् आग्नेयुक्ष्वा हि एतवश्वासो देवसातपः अरं वहन्ति मन्यवे युक्ष्वा हि देव ऊतमाश्वा अग्नेरधीरिवः निहोता पूर्व्या सदः सम्यक् सवन्ति सरितो नदेना अनर्धृता मनसा वूयमानाः कुतस्य धारा अपि चाकशीमिरण्ययो वेतसो मध्ये अग्नेः रुचेत्वा भासेत्वा ज्योतिषेत्वा अबोधितं विश्वस्य भुवनस्य वाजिनमग्नेर्विश्वारणस्य च अग्निर्ज्योतिषा ज्योतिष्मान् रुक्मो वर्चसा वर्चस्वान् सहस्रासि सहस्रायित्वा आदित्यं गर्भं वयसा समचित् सहस्रस्य प्रतिमां विश्वरूपं परिव्रजृहरसां माभिभास्ताः शतायुषं कृणुहि इच्छीयमानः वातस्य ज्योतिं वर्णस्य नाभिमश्वं जज्ञानशरीरस्य मध्ये शिशुं नदीना हरिमद्रिबुद्धमग्ने माघीषीः परमे व्योमन् अजस्रमिन्दुमरुषं भुरण्यमग्निमीडे पूर्वचित्तिं नमोभिः सपर्वविरृतः कल्पमानो गां माहीसीरदितिं विराजं वरुत्रीं त्वष्टुर्वरुणस्य नाभिमभिजज्ञाना परस्मात् महीसाहस्रीमसुरस्य मायामग्ने माघीषी परमे व्योमन् यो अग्निरग्नेरद्यजायतः शोका पृथिव्या उत वा दिवस्परि येन प्रजा विश्वकर्मा जजानतमग्नेहेडः परिते वरुणक्तोः चित्रं देवानामुदगादनीकं चक्ष्पुर्रित्रस्य वरुणस्य आग्नेः
आपराज्या वा पृथिवी अन्तरिक्ष सूर्य आत्मा जगतस्तस्तुष्टस्यः इमं माहीसीर्द्विपादं पशुः सहस्राक्षो मेधाय चीयमानामयुं पशुं मेदमग्नेषु शश्वा तेन चिन्वा अनन्तस्मो निषीदमयुं ते शुगृच्छतो यन्विश्वस्तं ते शुगृच्छतुः इमं माहि क्षीरे कशपं पशुं कनिक्रदं वाजिनं वाजिनेषु घोरमारण्यमनुते दिशामि तेन चिन्वानस्तं यो निषीद घोरं तेषु गृच्छतु यं द्विष्मस्तं तेषु गृच्छतोः इमसाहस्रशतधारमुत्स्यं व्यच्यमाना सतिरस्य मध्ये घृतं दुहानामदितिं जना आयाग्ने माहि सीहि परमे व्योमन् गवयमारण्यमनुते दिशामि तेन चिन्वा अनस्तन्यो निषीदगवयं ते शुगृच्छतु यं दुष्मन्तं ते शुगृच्छतुः इममूर्णायं वरुणस्य नाभिं त्वचं पशूनां द्विपदां चतुष्पदां त्वष्टः प्रजानां प्रथमं च नित्रमग्ने माहिसीः परमे व्योमन् उष्टमारण्यमनुते दिशामि तेन चिन्मानस्तन्यो निषीद उष्ट्रं ते शुगृच्छतु यं दुष्मस्तं ते शुगृच्छतुः अजो ह्यग्नेरजनिष्टशोकात्सो अपश्यज्जनितारमग्ने तेन देवा देवतामग्रमायास्तेन रोहमायन्नुपद्मेधामेध्यासः शरभमारण्यमनुते दिशामि तेन चिन्मानस्तन्यो निषीदाः शरभं ते शुगृच्छतु यं विष्णुस्तं ते शुगृच्छतुः त्वं यविष्टदाशोण्डोपाहि शृणुधीगिररक्षातोकमुतत्मनाः अपान्ते मनसादयाम्यपां त्वोद्मन्त्वादयाम्यपां त्वावस्मन्त्वादयाम्यपां त्वा ज्योतिषि साधयाम्यपां त्वायने साधयाम्यर्णवे त्वा सदने साधयामि समुद्रे त्वा सदने साधयामि शरीरे त्वा सदने साधयाम्यपां त्वा अक्षये साधयाम्यपां त्वा सदिशि साधयाम्यपां त्वा सदने साधयाम्यपां त्वां सदस्ते साधयाम्यपां त्वा योनौ साधयाम्यपां त्वा पुरीशे साधयाम्यपां त्वा पादसी साधयामि गायत्रे त्वा छन्दसा साधयामि त्वेष्णुवेन त्वा छन्दसा साधयामि जागतेन त्वा छन्दसा साधयामनुष्ठेभ्येन त्वा छन्दसा साधयामि पाङ्क्येन पाङ्क्तेन त्वा छन्दसा साधयामि अयं पुरो भुवनस्य प्राणो भौवायनो वसन्तप्राणायनो गायत्री वासन्ति गायत्रे गायत्रं गायत्रा त्रिवृतो रदन्तरं वसिष्ठऋषिः प्रजापति गृहीतया त्वया प्राणं गृह्णामि प्रजाभ्यः अयं दक्षिणा विश्वकर्मा तस्य मनो वैश्वकर्मणं ग्रीष्ममानसस्त्रिष्टुग्रैस्मे त्रिष्टभः स्वारं स्वारादन्तर्यामोऽन्तर्यामात् पंचदशात् बृहद्भरद्वाजुरुचिः प्रजापति गृहीतया त्वया मनो गृह्णामि प्रजाभ्यः अयं पश्चाद् विश्वव्यचास्तस्य चक्षुर्वैश्वव्यचसं वक्षश्चाक्षुषो जगति वार्षी जगत्या रुक्षमं रुक्षमाच्चक्र शुक्रात् सप्तदशाद्वै रूपं जमदग्निर्ऋषि प्रजापति गृहीतया त्वया चक्षुर्गृह्णामि प्रजाभ्यः इदमुत्तरा स्वस्तशक्रशोदः सौवसरश्चोत्यनुष्टुभ शारद्यनुष्टवः ऐडमैडानमन्दिन एकवीशाद्वैराजं विश्वामित्र ऋषिः प्रजापति गृहीतया त्वया श्रोत्रं गृह्णामि प्रजाभ्यः इयमुपरि मतिस्तस्यैवाज्मात्या हेमन्तो हेमन्ती वङ्गी निधनवन्निधनवद अग्रयनात्रिणवत्रयस्त्रिजौ त्रिणवत्रयस्त्रियाभ्यः शाक्वररेवते विश्वकर्मा ऋषिः प्रजापति गृहीतया त्वया वाचं गृह्णामि प्रजाभ्यः ओम शान्ति शान्ति शान्तिः।